निगमाय सुकर्म बोधिने मुनये जैमिनये च सूत्रिणे शबराय च भाष्यकारिणे नम ईशाय कुमारिलात्मने श्रीगुरुभ्यो नमः। वयमिदानीं मीमांसा न्यायप्रकाशः इति ग्रन्थस्य अध्ययनं कुर्मः। मीमांसायां प्रविविक्षूणां सुलभप्रवेशाय उपकारकः ग्रन्थः भवति मीमांसा न्यायप्रकाशः। मीमांसायां ये च न्यायाः निरूपिताः सन्ति तेषां प्रकाशनं करोति। मीमांसा शास्त्रे विद्यमानः प्रमुखः प्रकरणग्रन्थः भवति मीमांसा न्यायप्रकाशः। मीमांसा न्यायानां प्रकाशनं प्रकटनम् अयं ग्रन्थः करोति। भारतीयदर्शनं द्विविधं भवति, आस्तिकदर्शनं नास्तिकदर्शनम् इति। आस्तिकदर्शनं षट्प्रकारकं भवति: सांख्यं, योगः, न्यायः, वैशेषिकं, मीमांसा, वेदान्तः इति। षट्सु आस्तिकदर्शनेषु अन्यतमं दर्शनं भवति मीमांसा इति। मीमांसा इति पदस्य पूजितविचारः इत्यर्थः। वेदवाक्यानाम् अर्थनिर्णयः क्रियते इत्यतः मीमांसायाः पूजितत्वम्। मानपूजायाम् इत्यस्मात् धातोः जिज्ञासार्थे सन्प्रत्ययः विहितः। एवञ्च मीमांसा इति पदस्य निष्पत्तिर्भवति, परन्तु जिज्ञासा पुरुषकृतिसाध्या न भवति इत्यतः विचारार्थे लक्षणा स्वीक्रियते। एवञ्च पूजितविचारः इति मीमांसा पदस्य अर्थो भवति। न्यायः इति अपरं पदं वर्तते। पञ्चाङ्गमधिकरणं न्यायः इति व्युत्पत्तिः। मीमांसायाम् अधिकरणरूपेण विषयाः निरूप्यन्ते, वेदवाक्यानाम् अर्थनिर्णयः क्रियते। अधिकरणे प्राधान्येन पञ्च अंशाः भवन्ति: विषयः, संगतिः, पूर्वपक्षः, राद्धान्तः इति। विषयः नाम संशयः, राद्धान्तः नाम सिद्धान्तः। एवं पञ्च अंशाः भवन्ति। केचन प्रयोजनमपि मेलयित्वा षडंशाः इति वदन्ति। एवञ्च एतादृश विषयोपेतं भवति अधिकरणम्। अधिकरणमेव न्यायः। तादृशन्यायानां प्रकटनम् अयं ग्रन्थः करोति इत्यतः मीमांसा न्यायप्रकाशः इति नाम सार्थकतां भजते। प्रमाणैः अर्थपरीक्षणं न्यायः इत्यपि व्युत्पत्तिः दृश्यते। विद्यादिभिः प्रमाणैः अर्थस्य, वेदवाक्यगत अर्थस्य निर्णयः क्रियते इत्यतः न्यायपदस्य प्रयोगः मीमांसायां भवति। एवञ्च प्राधान्येन मीमांसायां यानि च अधिकरणानि भवन्ति, ये च न्यायाः भवन्ति, तेषां प्रकाशनं प्रकटनं करोति इत्यतः मीमांसा न्यायप्रकाशः इति ग्रन्थस्य नाम सार्थकतां भजते। अयं मीमांसा न्यायप्रकाशः इत्याख्यः ग्रन्थः आपदेवेन प्रणीतः। अस्य मङ्गलश्लोकः एवं भवति: यत्कृपालेशमात्रेण पुरुषार्थचतुष्टयं प्राप्यते तमहं वन्दे गोविन्दं भक्तवत्सलम्। अनन्तगुणसम्पन्नमनन्तभजनप्रियम् अनन्तरूपिणं वन्दे गुरुमानन्दरूपिणम् इति द्वौ श्लोकौ भवतः। कृपा नाम दया। तादृश कृपायाः लेशो नाम कणः। ईषत्कृपामात्रेण यस्य भगवतः गोविन्दस्य ईषत्कृपया पुरुषार्थचतुष्टयं प्राप्यते। धर्मः, अर्थः, कामः, मोक्षः इति पुरुषार्थचतुष्टयं। तादृशस्य पुरुषार्थचतुष्टयस्य प्राप्तिर्भवति। तं गोविन्दं भक्तवत्सलम् अहं वन्दे इति। गोविन्दः भक्तवत्सलः, भक्तजनेषु वात्सल्यगुणोपेतः। भक्तवत्सलः इति पदप्रयोगात् भक्तरूपस्य आपदेवस्य अभीष्टं सिद्ध्यति इति ज्ञायते। मङ्गलाचरणं ग्रन्थस्य आदौ क्रियते। कुतः इत्युक्ते निर्विघ्नपरिसमाप्त्यर्थं। निर्विघ्नेन ग्रन्थस्य पूरणं भवतु इति। एवं भक्तवत्सलपदप्रयोगादेव निर्विघ्नेन समाप्तिमेति इति ज्ञायते। तादृश गोविन्दं वन्दे नमामि इति नमस्कारपूर्वकं मङ्गलाचरणं क्रियते। अनन्तदेवः इति आपदेवस्य पिता भवति, स एव गुरुः। तादृशं गुरुं नमस्करोति।
अनन्तगुणसम्पन्नं सः कीदृशः इत्युक्ते अनन्तगुणसम्पन्नः बहुविधगुणाः तस्मिन् सन्ति अतः अनन्तगुणसम्पन्नः इति स्तुतं विद्यते तादृश अनन्तैः गुणैः सम्पन्नः अनन्तगुणसम्पन्नः तादृश अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तस्य भगवतः भजने प्रीतिमन्तम् अनन्तरूपिणम् अनन्तनामानं रूपपदं प्रकृते नाम्नि वर्तते रूप्यते बोध्यते इति नाम रूपम् अनन्तरूपिणम् अनन्तनामानं गुरुम् आनन्दरूपिणम् आनन्दं ब्रह्मेति व्यजानात् इति आनन्दपदं ब्रह्म ब्रूते तादृश ब्रह्मरूपिणं गुरुम् अहं वन्दे इति भगवतः गोविन्दस्य पितुः गुरोः अनन्तदेवस्य च वन्दनं ग्रन्थादौ कृतं ग्रन्थस्य पंक्तिः भवति इह खलु परमकारुणिकेन भगवता जैमिनि ऋषिणा अथातो धर्मजिज्ञासा इत्यादिना 12 अध्यायेषु धर्मो विचारितः इति तत्र वेदेन प्रयोजनम् उद्दिश्य विधीयमानः अर्थः धर्मः यथा यागादिः स हि यजेत स्वर्गकामः इत्यादि वाक्येन स्वर्गमुद्दिश्य विधीयते अस्य विवरणं चित्रमुखेन आदौ पश्यामः मीमांसायाः सूत्रकारः भवति भगवान् जैमिनिः मीमांसायाम् आद्यं सूत्रं भवति अथातो धर्मजिज्ञासा इति त्रिपदात्मकं सूत्रमिदम् अथ अतः धर्मजिज्ञासा इति अथ शब्दस्य अनन्तरम् इत्यर्थः यतः मंगलानन्तरारम्भा प्रश्नकार्ष्णे अथो अत इति प्रमाणात् अनन्तरम् इत्यर्थः प्रकृते वेदाध्ययनानन्तरम् इत्यर्थः स्वीक्रियते यतः अग्रे धर्मजिज्ञासा कर्तव्या अस्ति धर्मजिज्ञासा तु वेदाध्ययनानन्तरमेव भवितुमर्हति इत्यतः अथ शब्दस्य वेदाध्ययनानन्तरम् इत्यर्थः अतः वेदाध्ययनस्य अर्थज्ञानरूपदृष्टप्रयोजनकत्वात् धर्मस्य वेदार्थस्य जिज्ञासा विचारः कर्तव्यः इति प्रथमसूत्रस्य अर्थः यदि धर्मविचारः कर्तव्यः तत्र मीमांसा एव शरणी कर्तव्या कुतः इत्युक्ते निर्णयः मीमांसाधीनः भवति मीमांसायां 12 अध्यायाः सन्ति अतः 12 लक्षणी इत्यपि नाम प्रत्येकस्मिन्नपि अध्याये प्रत्येकं विचारः विचारितः प्रथमाध्याये धर्मप्रमाणानि निरूपितानि द्वितीयाध्याये कर्मभेदः निरूपितः तृतीयाध्याये शेषशेषिभावः चतुर्थाध्याये प्रयुक्तिः अर्थात् प्रयोज्य प्रयोजक भावः पंचमाध्याये क्रमनिरूपणं षष्ठाध्याये अधिकारः सप्तमाध्याये अतिदेशः अष्टमाध्याये विशेषरूपेण अतिदेशः नवमाध्याये ऊहः दशमाध्याये बाधः एकादशाध्याये तन्त्रं द्वादशाध्याये प्रसङ्गः इति क्रमेण विषयाः विचारिताः सन्ति प्रथमाध्याये विद्यादीनि 8 प्रमाणानि निरूपितानि यथा विध्यर्थवाद मंत्रस्मृत्याचार नामधेय वाक्यशेष सामर्थ्यानि इति विधिवाक्यस्य उदाहरणं भवति अग्निहोत्रं जुहोति यच्च वेदवाक्यम् अज्ञातं नूतनं विषयं विधत्ते अप्राप्तं विषयं विधत्ते तद्वाक्यं विधीहि अग्निहोत्रं जुहोति अर्थवादो नाम प्राशस्त्य निन्दान्यतरपरं वेदवाक्यं यच्च वेदवाक्यं स्तुतिं वा निन्दां वा समर्पयति तद्वाक्यम् अर्थवादः वायुर्वै क्षेपिष्ठा देवता इति उदाहरणं प्रयोग समवेत अर्थस्मारकः मन्त्रः अथवा अयं मन्त्रः इति याज्ञिकसमाख्यानं यत्र वर्तते सः मन्त्रः उदाहरणं भवति उरुप्रतस्व इति स्मृतिवाक्यं मन्वादिभिः प्रणीतं वेदवाक्यानाम् अनुभवेन जन्यः ग्रन्थविशेषः स्मृतिः अष्टकाः कर्तव्या इति तदुदाहरणम् आचारः सताम् आचारः होलाकोत्सवः नामधेयं नाम अग्निहोत्रादि कर्मणः नाम यद्भवति अग्निहोत्रमिति तदेव नामधेयं वाक्यशेषः तेजो वै घृतम् इत्यादि रूपः अर्थवादस्यैव रूपान्तरं भवति
यः अर्थवादः संदिग्धस्य अर्थस्य निर्णायको भवति तद्वाक्यम् अथवा सः अर्थवादः वाक्यशेषः भवति। तेजो वै घृतम् इति उदाहरणं सामर्थ्यं भवति स्रुवेण अवद्यति इत्यादौ। स्रुवादिपदार्थगतसामर्थ्यमेव सामर्थ्यपदेन उच्यते। सामर्थ्यं नाम शक्तिः। एवं विद्यादीनि अष्टौ प्रमाणानि धर्मप्रमाणानि भवन्ति। तेषां निरूपणं प्रथमाध्याये क्रियते। एतेषां विद्यादीनामेव निरूपणं मीमांसा न्यायप्रकाशे क्रियते। पूर्वोक्तरीत्या मीमांसायां 12 अध्यायाः सन्ति। प्रत्येकस्मिन्नपि अध्याये एकैकः विषयः विचारितः। प्रथमाध्याये धर्मप्रमाणानि, द्वितीयाध्याये शब्दान्तर अभ्यास संख्या संज्ञा गुणप्रकरणान्तरैः प्रमाणैः कर्मभेदः अर्थात् भावनाभेदः निरूपितः। तृतीयाध्याये श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यारूपादिभिः प्रमाणैः शेषशेषिभावः अर्थात् अंगाङ्गिभावः निरूपितः। चतुर्थाध्याये प्रयोज्यप्रयोजकभावः निरूपितः। पंचमाध्याये श्रुत्यर्थपाठस्थानमुख्य प्रवृत्तिः इत्यादिभिः प्रमाणैः क्रमः निरूपितः। षष्ठाध्याये अधिकारः। सप्तमाध्याये अतिदेशः। प्रकृतौ यथानुष्ठानं भवति तथैव विकृतौ अपि अनुष्ठानं कर्तव्यम् इति विचारः अत्र भवति। प्रकृतिवद् विकृतिः कर्तव्या इति अतिदेशशास्त्रम्। एवम् अष्टमाध्याये विशेषरूपेण अतिदेशविचारः। नवमाध्याये ऊहः। प्रकृतौ अन्यथा दृष्टस्य विकृतौ अन्यथाकरणम् ऊहः इति तन्निरूपणम्। दशमाध्याये बाधः। पदार्थानाम् अननुष्ठानं बाधः। एवं तन्त्रम् अनेकोद्देशेन सकृदनुष्ठानं तन्त्रमिति प्रसंगः। अन्यतः लाभप्रयुक्त अंग अननुष्ठानम् इति तन्निरूपणम्। वेदस्य पंचभागाः सन्ति। विधिः, मन्त्रः, नामधेयं, निषेधः, अर्थवादः इति। तेषामेव निरूपणं मीमांसा न्यायप्रकाशे क्रियते। एवं धर्मलक्षणविचारः प्रचलति। वेदेन प्रयोजनमुद्दिश्य विधीयमानः अर्थः धर्मः इति लक्षणं ग्रन्थे निरूपितं। वेदः अपौरुषेयं वाक्यमिति ऋग्वेदादिरूपः। स्वर्गादिकं प्रयोजनम्। अर्थो नाम अनर्थभिन्नः इत्यर्थः। एवञ्च लक्षणस्य समन्वयः भवति यागादौ। यतः ज्योतिष्ठोमादि यागः वेदेन विहितः। ज्योतिष्ठोमेन स्वर्गकामो यजेत इत्यादि वाक्येन वेदविहितत्वमस्ति। स्वर्गादिरूप प्रयोजनवान् भवति अयं यागः। एवम् अनर्थभिन्नोऽपि भवति। अतः ज्योतिष्ठोमादौ लक्षणसमन्वयः भवति। धर्मलक्षणेऽस्मिन् त्रीणि दलानि सन्ति। वेदप्रतिपाद्यत्वं, प्रयोजनवत्वम्, अर्थत्वमिति। यदि प्रथमदलम् अनुपादीयते तदा लक्षणं भवति प्रयोजनवत्वे सति अर्थत्वं धर्मः इति। तेन च भोजने अतिव्याप्ति। यतः भोजनं प्रयोजनवत् एवं अनर्थभिन्नमपि भवति। अतः भोजने अतिव्याप्ति तन्निवारणाय वेदप्रतिपाद्यत्वम् इति दलम् अपेक्षितं भवति। यदि द्वितीयदलम् अनुपादीयते तदा लक्षणं भवति वेदप्रतिपाद्यत्वे सति अर्थत्वमिति। तेन च स्वर्गे अतिव्याप्ति। यतः स्वर्गः वेदेन प्रतिपादितः अनर्थभिन्नः अपि। अतः स्वर्गे अतिव्याप्तिः तन्निवारणाय प्रयोजनवत्वम् इति दलम् अपेक्षते। स्वर्गः प्रयोजनवान् न भवति, साक्षात् प्रयोजनमेव भवति। अतः प्रयोजनवत्वम् इति दलस्य उपादानेन अतिव्याप्तिः न भवति। अर्थत्वमिति दलस्य अनुपादाने वेदप्रतिपाद्यत्वे सति प्रयोजनवत्वं धर्मः इति लक्षणं भवति। तेन च शेनयागे अतिव्याप्ति। यतः शेनयागः शेनेन अभिचरन् यजेत इति वाक्येन वेदेन प्रतिपादितः। अभिचाररूप प्रयोजनवान् अपि भवति शेनयागः। अतः शेनयागे अतिव्याप्तिः। वस्तुतः अयं शेनयागः अधर्मः भवति। अतः तन्निवारणाय अर्थत्वम् इति दलम् अपेक्षते। एवञ्च धर्मलक्षणस्य समन्वयस्तु ज्योतिष्ठोमादि यागे भवति।
यागादिः धर्मलक्षणलक्ष्यः भवति। आदिना दानस्य ग्रहणम्, एवं होमस्य ग्रहणं, दध्यादि द्रव्यस्य ग्रहणम्, आरुण्यादि गुणस्य ग्रहणं, यत्नस्य अर्थात् भावनायाः अपि ग्रहणं भवति। एवं दानं, यागः, होमः, द्रव्यं, गुणः, भावना एतत् सर्वं धर्मः भवति। मीमांसायाम् एतादृशधर्मलक्षणानि दृश्यन्ते। वेदबोधितश्रेयस्साधनताको धर्मः इति मीमांसा परिभाषायां, वेदप्रतिपाद्यप्रयोजनवदर्थो धर्मः इति अर्थसङ्ग्रहे, वेदबोधितश्रेयस्साधनताको धर्मः इति भाटरहस्ये, वेदेन प्रयोजनमुद्दिश्य विधीयमानः अर्थः धर्मः इति मीमांसा न्यायप्रकाशे धर्मलक्षणं दृश्यते। सम्प्रति वयं ग्रन्थस्य पङ्क्तिं पश्यामः। इह खलु परमकारुणिकेन भगवता जैमिनिऋषिणा अथातो धर्मजिज्ञासा इत्यादिना 12 अध्यायेषु धर्मो विचारितः। इह खलु इति वाक्यालङ्कारे परमकारुणिकः भगवान् जैमिनिः अत्यन्त करुणाशीलः भवति। पूज्यः ऐश्वर्यादि गुणोपेतः जैमिनि ऋषिः भवति। तादृश जैमिनि ऋषिः 12 अध्यायेषु अर्थात् 12 लक्षण्याम् अर्थात् मीमांसायां धर्मं विचारितवान्। धर्मविचारावसरे सूत्रं प्रणीतम् अथातो धर्मजिज्ञासा इति। एवञ्च मीमांसायाम् आदिमं सूत्रं भवति अथातो धर्मजिज्ञासा इति। प्रतिज्ञासूत्रमिदम् आदौ धर्मविचारः क्रियते इति प्रतिज्ञां कृत्वा द्वितीयसूत्रादारभ्य मीमांसाशास्त्रस्य अर्थात् वेदार्थविचारस्य निरूपणं क्रियते। केवलं धर्मविचारः न क्रियते, अपि तु अधर्मस्यापि विचारः क्रियते। एवं धर्मपदम् उपलक्षणं भवति। धर्माधर्मयोः विचारार्थमेव प्रवृत्तं दर्शनं मीमांसा। धर्मस्य लक्षणमुक्तं वेदेन प्रयोजनमुद्दिश्य विधीयमानः अर्थः धर्मः। यः वेदेन विहितः, प्रयोजनमुद्दिश्यापि विहितः, अनर्थभिन्नोऽपि भवति, सः धर्मः। धर्मलक्षणलक्षणं तु यागादि। यागादौ धर्मलक्षणस्य समन्वयो भवति। सः यागादिः कथं विहितः इत्युक्ते यजेत स्वर्गकामः इत्यादि वेदवाक्येन विहितः। यजेत स्वर्गकामः इति वेदवाक्यं। तादृश वेदवाक्येन यागः विहितः, स्वर्गादि प्रयोजनमुद्दिश्य विहितः। सः यागः अनर्थभिन्नोऽपि भवति, अतः धर्मः। एतादृश धर्मरूपः यागः वेदवाक्येन विहितः, स्वर्गादि फलमुद्दिश्य विहितः इति ग्रंथपंक्तिः। मीमांसा दर्शन का सूत्रकार है भगवान जैमिनि ऋषि। मीमांसा दर्शन का पहला सूत्र है अथातो धर्म जिज्ञासा। ऐसा मीमांसा में 12 अध्याय है, इसलिए 12 लक्षणी भी कहते हैं। मीमांसा दर्शन में धर्म का विचार किया जाता है, धर्म के साथ अधर्म का भी विचार किया जाता है। अथातो धर्म जिज्ञासा इस सूत्र में 3 पद है। अथ, अतः, धर्म जिज्ञासा। ऐसा अथ शब्द का वेदाध्ययन के बाद में ऐसा अर्थ है। अतः वेदाध्ययन का फल दृष्टफल है, दृष्टफल में भी अर्थज्ञान रूप फल है। धर्म जिज्ञासा पद का अर्थ वेदार्थ का विचार करना चाहिए, ऐसा। धर्म का लक्षण है वेदेन प्रयोजनमुद्दिश्य विधीयमानः अर्थः धर्मः। ऐसा वेद से विहित हो, प्रयोजनम माने फल है, फल को उद्देश्य करके विहित हो, और अनर्थ भिन्न हो, नरक वगैरह अनर्थ है, उस तरह का अनर्थ फल का उत्पादक नहीं हो, वह धर्म है। धर्म लक्षण का समन्वय होता है याग में। याग आदि ही ऐसा ग्रंथ की पंक्ति है। आदि पद से हवन का ग्रहण करना है, दान का ग्रहण करना चाहिए, और प्रयत्न को लेना है, गुण को लेना है। याग का विधान
यजेत स्वर्ग कामः, इस तरह का वेद वाक्य से किया जाता है। स्वर्ग को उद्देश्य करके वेद वाक्य से याग का विधान किया जाता है। सर्वेभ्यः धन्यवादाः।